ॐ हं हनुमते नमः श्रीहनुमान्स्तोत्रम् अञ्जनेयो महावीरो हनुमन्मारुतात्मजा तत्त्वज्ञानप्रदासिता देवीमुद्राप्रदायका अशोकवनिकाच्छता सर्वमायाविभञ्जनः सर्वबन्धविमोक्ता च रक्षो विध्वंसकारका परविद्या परिहारा परशौर्यविनाशनः पर मंत्र निराकर्ता पर यंत्र सर्वग्रह विनाशी भीमसेन सहायकृत सर्वुखर सर्व लोकचारी मनोजवा पारिजातद्रमूलस्था सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकाया सर्वरोगहरा प्रभु बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यश्चतुरानना कुमारब्रह्मचार्य ी च चा, रत्नकुण्डलदीतिमान् सञ्चलद्वालसन्नद्धलम्बमानशिखोज्ज्वलः गन्धर्वविद्यतत्त्वज्ञो महाबलपराक्रमः कारागृहविमोक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकाप्राज्ञो रामदूता प्रतापवान् सूता सीता शोक वानराकेसरीसुता सीताशोकनिवारका अञ्जनागर्वसम्भुतो बालार्कसदृशानना विभीषणप्रियकरो दशग्रीवकुलान्तका लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवीरामभक्तो दैत्यकार्यविघातकः अक्षहन्ता काञ्चनाभ पञ्चवक्त्रो महा Sampai